देवीनारायणीयं दशकं 40 प्रार्थना। आद्येति विद्येति च कथ्यते या चोदयेद्बुद्धिमुपासकस्य ध्यायामि तामेव सदापि सर्व चैतन्यरूपां भवमोचनीं त्वाम् प्रतिष्ठितान्तःकरणेस्तु वाङ्मे वदामि सत्यं न वदाम्यसत्यम् सत्योक्तिरेनं परिपातु मां मे श्रुतं च मा विस्मृतिमेतु मातः तेजस्वि मेदितमजस्रमस्तु मा परद्वेषमतिश्च देवी करोमि वीर्याणि समं सुहृद्भिर्विद्या परा सावतु मां प्रमादात् त्वं रक्ष मे प्राणशरीरकर्म ज्ञानेन्द्रियान्तःकरणानि देवी भवन्तु धर्मा मयि वैदिकास्ते निराकृतिर्मास्तु मितः कृपार्द्रे यत् श्रूयते यत् खलु दृश्यते च तदस्तु भद्रं सकलं यजत्रे त्वां संस्तुवन्नस्तसमस्तरोग आयुष्शिवे देवहितं नयानि अविघ्नमाया त्विह विश्वतो मे ज्ञानं प्रसन्ना मम बुद्धिरस्तु नावेव सिन्धुं दुरितं समस्तं त्वत्सेवयैवातितरामि देवी उर्वारुकं बन्धनतो यथैव तथैव मुच्येय च कर्मपाशात् त्वां त्र्यम्बकां कीर्तिमतीं यजेय सन्मार्गतो मां नय विश्वमातः क्षीणायुषो मृत्युगतान् स्वशक्त्या दीर्घायुषो वीतभयान् करोषि सङ्गच्छतः संवदतश्च सर्वान् परोपकारैकरतान् कुरुष्व मर्त्यो ह्यहं बालिशबुद्धिरेव धर्माणभिज्ञोऽप्यपराधकृच्च हा दुर्लभं मे कपिहस्तपुष्प सुमाल्यवच्चीर्णमिदं नृजन्म यथा पता वारि यथा च गौस्वं वत्सं तथा धावतु मां मनस्ते विश्वानि पापानि विनाश्य मे यत् भद्रं शिवे देहि तदार्तिहन्त्री बहूक्तिभिः किं विदितस्त्वयाहं पुत्रशिशुस्ते न च वेद्मि किञ्चित् आगच्छ पश्यानि मुखारविन्दं पदाम्बुजाभ्यां सततं नमस्ते श्रीमात्रे नमः।